पाठ पंचम प्रथमः पुरुषः तीनों लिंगों में तुम और मैं के सिवा जब कर्ता कोई और आता है किसी का नाम यह वह या प्रथम पुरुष कहलाता है। संस्कृत भाषा में तीन पुरुष होते हैं और प्रत्येक पुरुष में तीन वचन होते हैं। पुरुष, प्रथम पुरुष, मध्यम पुरुष, उत्तम पुरुष। प्रस्तुत पाठ में हम प्रथम पुरुष के विषय में पढ़ेंगे। प्रथम पुरुष में तीनों लिंगों का प्रयोग किया जाता है। कर्ता, संज्ञा या सर्वनाम कोई भी हो सकते हैं। कर्ता, लिंग, एक वचन, द्विवचन, बहुवचन। संज्ञा, पुल्लिंग, नरः, नरौः, नराः। स्त्रीलिंग, बालिका, बालिके, बालिकाः। नपुंसकलिंग, फलम, फले, फलानि। सर्वनाम, पुल्लिंग, सह, तौ, ते। स्त्रीलिंग, सा, ते, ताः। नपुंसकलिंग, तत्, ते, तानि। धातु प्रत्यय, तीनों लिंगों में अति, पठ जमा अति, पठते। अतः, पठ जमा अतः, पठतः। अन्ते, पठ जमा अन्ते, पठन्ते। क्रिया व कर्ता एक ही पुरुष व वचन के होते हैं। प्रथम पुरुष एक वचन, पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग। एषः कः अस्ति, एषः बालकः अस्ति, बालकः पठति। एषा का अस्ति, एषा बालिका अस्ति, बालिका पठति। एतत् किम् अस्ति, एतत् पत्रम् अस्ति, पत्रं पतति। सः कः अस्ति, सः काकः अस्ति, काकः उड्डयति। सा का अस्ति, सा कोकिला अस्ति, कोकिला गायते। तत् किम् अस्ति, तत् पुष्पम् अस्ति, पुष्पं विकसति। अयं कुक्कुरः अस्ति, कुक्कुरः किं करोति, कुक्कुरः धावति। इयम् अजा अस्ति, अजा किं करोति, अजा चरति। इदं चक्रम् अस्ति, चक्रं किं करोति, चक्रं भ्रमति। सः चलति, सा धावति, तत् पतति। एषः हसति, एषा गायते। एतत् विकसते। अयं खादते, इयं नृत्यते, इदं चलते। सः कः अस्ति, सा का अस्ति, तत् किम् अस्ति, सः बालः अस्ति, सा बाला अस्ति, तत् पुष्पम् अस्ति। सः अकुलः अस्ति, सा सुकृतिः अस्ति, तत् कमलम् अस्ति। प्रथम पुरुष द्विवचन, पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग। एताव कौ स्तः, एताव बालकौ स्तः, बालकौ क्रीडतः। एते के स्तः, एते बालिके स्तः, बालिके नृत्यतः। एते के स्तः, एते याने स्तः, याने चलतः। तौ कौ स्तः, तौ हस्तौ स्तः, हस्तौ नमतः। ते के स्तः, ते कलिके स्तः, कलिके विकसतः। ते के स्तः, ते नेत्रे स्तः, नेत्रे पश्यतः। इमौ कृषिकौ स्तः, कृषिकौ क
किम कुरुतः? कृषिकौ कर्षतः। इमे वर्तिके स्तः। वर्तिके किम कुरुतः? वर्तिके तरतः। इमे विमाने स्तः। विमाने किम कुरुतः? विमाने उत्पततः। तौ चलतः। ते धावतः। ते पततः। एतौ हसतः। एते गायतः। एते विकसतः। इमौ खादतः। इमे नृत्यतः। इमे चलतः। तौ कौ स्तः? ते के स्तः? ते के स्तः? तौ बालौ स्तः। ते बाले स्तः। ते पुष्पे स्तः। तौ अकुलः पारसः च स्तः। ते सुकृतिः मणिः च स्तः। ते कमले स्तः। प्रथम पुरुष बहुवचन। पुल्लिंग स्त्रीलिंग नपुंसकलिंग। एते के सन्ति? एते सैनिकाः सन्ति। सैनिकाः रक्षन्ति। एताः काः सन्ति? एताः ललनाः सन्ति। ललनाः पचन्ति। एतानि कानि सन्ति? एतानि कमलानि सन्ति। कमलानि विकसन्ति। ते के सन्ति? ते नराः सन्ति। नराः वदन्ति। ताः काः सन्ति? ताः कन्याः सन्ति। कन्याः क्रीडन्ति। तानि कानि सन्ति? तानि फलानि सन्ति। फलानि पतन्ति। इमे सिंहा सन्ति। सिंहाः किं कुर्वन्ति? सिंहाः गर्जन्ति। इमाः चटकाः सन्ति। चटकाः किं कुर्वन्ति? चटकाः कूजन्ति। इमानि चक्राणि सन्ति। चक्राणि किं कुर्वन्ति? चक्राणि भ्रमन्ति। ते चलन्ति। ताः धावन्ति। तानि पतन्ति। एते हसन्ति। एताः गायन्ति। एतानि विकसन्ति। इमे खादन्ति। इमाः नृत्यन्ति। इमानि चलन्ति। ते के सन्ति? ता काः सन्ति? तानि कानि सन्ति? ते बालाः सन्ति। ताः बालाः सन्ति। तानि पुष्पाणि सन्ति। ते अकुलः पारसः विकासः च सन्ति। ताः सुकृतिः मणिः प्रकृतिः च सन्ति। तानि कमलानि सन्ति।